अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौद्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरतिवन्तोऽष्टूयमानोऽप्यवणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायसत्कृतृभ्यो नम ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तत् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य नमस्कारः महोदय। आं मान्यः नमो नमः। प्रकरणस्य अस्य सप्तसप्ततितमः पाठः अस्माकं क्रमे सम्पन्नः अभूत्। तत्र वयं क्षियोदीर्घात् इत्यत्र प्रसङ्गवशात् तत्र तकारस्य नकारादेशविधायकं सूत्रं क्षियोदीर्घात् इति पठितं। तत्र प्रसङ्गवशात् इडागमस्य निषेधः कश्चन पूर्वं पठितः स्मृतः श्युकः कितिः। अतः श्रितः श्रितवान् भूतः भूतवान् इत्यादिषु तत्र इडागमः न भवति निष्ठायां परतः इति तत्र अस्माभिः विचारितं। ततः ऊर्णुय इति धातोः अपि निष्ठायां परतः तत्र इडागमस्य निषेधः अपेक्षितः। सः च एकाच उपदेशेन दात्तात् इत्यनेन न प्राप्नोति, यतोहि ऊरुणु धातुः एकाच नास्ति अनेकाच अस्ति। अतः अनेकाचि अपि अस्मिन् धातौ एकाच्त्वस्य अतिदेशः कृतः ऊर्णोतेर्नुवद्भावो वाच्यः इत्यनेन। अतः ऊरुणु धातुः अत्र नु धातुवत् जातः। ततः तदेव उक्तम् एकाच्त्वा तत्र इट् न भवति। अतः ऊर्णुतः नुतः वृतः इत्यादीनि तत्र उदाहरणानि भवन्ति इति तत्र उक्तम्। नाम ऊर्णुतः इत्यत्र इडागमः न भवति इति तत्र उक्तम्। वार्तिकसम्बद्धम् उदाहरणं तु ऊर्णुतः इत्येव। ततः नुतः वृतः इत्यत्रापि शुकः किति इत्यनेन प्राप्तस्य इडागमस्य निषेधः भवति इति वयं गतपाठे एतावन्तं विचारमत्र कृतवन्तः। मन्ये प्रवृत्तं पाठमादाय भवतां स्पष्टता स्यात्। यदि कश्चन प्रश्नः तर्हि वयं विचारयितुं शक्नुमः। अन्यथा अधुना अस्माकं क्रमे तत्र तमस्य पाठस्य आरम्भः भवति। यथा पूर्वम् उक्तमेव यत् इदानीं निष्ठासम्बद्धाः अष्टाध्याय्याम् इतरत्रापि या व्यवस्था उक्ता वर्तते तां व्यवस्थाम् आनीय अत्र स्मारयिष्यति, अथवा नूतना व्यवस्था या एतावता न पठिता ताञ्च उपस्थापयिष्यति। पठिता यथा पूर्वं शुकः किति इति व्यवस्था सा दृष्टा, या न पठिता एतावता सा व्यवस्था अधुना अवलोक्यते अस्माभिः। तत्र अग्रिमं सूत्रं भवति रदाभ्यां निष्ठातो नः पूर्वस्य चदः इति। रदाभ्यामिति पञ्चमी विभक्तेः द्विवचनान्तं भवति। निष्ठातः इति अव्ययं भवति। नः इति तत्र प्रथमाविभक्तेः एकवचनान्तं भवति विधीयमानं। पूर्वस्य इति षष्ठ्यन्तं च इति च अव्ययपदं भवति। सूत्रे एव सूत्रार्थः सन्निहितः वर्तते, विशेषेण कस्यचित् अनुवृत्तिपदस्य अपेक्षा नास्ति। सूत्रस्य अर्थं पश्यामः। रेफदकाराभ्यां परस्य नाम रेफात् परो वा भवतु दकारात् वा परो भवतु कः निष्ठाप्रत्ययः अथवा निष्ठासंज्ञकः प्रत्ययः अथवा निष्ठा तस्य निष्ठायाः यः तकारः निष्ठायाः तः निष्ठातः तस्य निष्ठातस्य नाम निष्ठायाः तकारस्य नकारादेशः स्यात् इति एतेन उच्यते। रदाभ्यां निष्ठा
तः हा इति सूत्रे वाक्यद्वयमस्ति। वाक्यद्वयोपेतः एषः सूत्रार्थः। अथवा वाक्यद्वयोपेतमिदं सूत्रं तत्र रदाभ्यां परस्य निष्ठा तस्य नः भवति इत्येकं, किञ्च निष्ठापेक्षया पूर्वस्य नाम निष्ठासंज्ञकात् पूर्वं यः अस्ति धातोः दकारः, तस्य दकारस्यापि किं भवति, नकारादेशः भवति। रेफात् परतः अथवा दकारात् परतः निष्ठापेक्षिता तस्याः निष्ठायाः अपि नकारादेशः भवति, नाम निष्ठातकारस्यापि नकारादेशः भवति। तस्माच्च निष्ठासंज्ञकात् प्रत्ययात् पूर्वं यदि दकारः अस्ति धातोः, तर्हि तस्यापि तत्र दकारस्य नकारादेशः भवति इति सूत्रस्य अर्थः। सम्यक्। तर्हि रेफात् परतः निष्ठायाः नकारस्य नत्वस्य उदाहरणं वयं पश्यामः। तत्र श्रुहिंसायाम् इति कश्चन धातुः भवति। शीर्णः इति प्रयोगः अस्माभिः साधनीयः अस्ति। श्रु धातोः निष्ठा इति सूत्रेण क्तप्रत्ययः भवति, तस्य त इति अवशिष्यते। श्रु त इति स्थिते तत्र पूर्वं पठितं सूत्रं स्मारयति। ऋत इद्धातोः इत्यनेन सूत्रेण श्रु इत्यत्र यः दीर्घः ऋकारः अस्ति तस्य स्थाने इदादेशः भवति। स च रपरसन् प्रवर्तते। इत अर्थात् इ अर्थात् रपरसन् सः इर् इति रूपं गृहीत्वा गच्छति। अतः तत्र श इर् त शिर् त इति जायते। ततः हलिच इत्यनेन शकारोत्तरवर्तिनः इकारस्य उपधः भूतस्य दीर्घः भवति शीर्त इति स्थिते वयं पश्यन्तः स्मः यत् रेफात् परतः निष्ठा तकारः अस्ति, अतः तस्य नकारादेशः भवति शीर्न। ततः अट्कुवाङ्नं व्यवायेऽपि नैव साक्षात् रेफात् परतः षकारः अस्ति, अतः क्षन्तव्यं नकारः अस्ति, अतः रसाभ्यां नोणः समानपद इत्यनेन सूत्रेण नकारस्य णत्वं भवति शीर्ण। ततः प्रकृते विभक्तिकार्ये कृते शीर्णः इति प्रयोगः सिद्धः भवति। शीर्णः नाम तत्र हिंसा यस्य कृता तादृशः कश्चन श्रुहिंसायाम् इत्यस्ति खलु शीरणः इति तथा उच्यते। महोदय, श्रृ धातुतः शी इति कथं भवति? शी इति कथं भवति इति वा? आं महोदय। श्रु इति ऋ इत्यस्य इदादेशः भवति खलु, ऋत् इद्धातोः यत् अधुना उक्तं। ओ, रुत् इत्तातुः एवं वा? इकारः तदनन्तरं भवति तस्मात् दीर्घः। हलि च इत्यनेन दीर्घः। हलि च इत्यनेन। अस्तु अस्तु। तत्र तु केवलं त प्रत्ययस्य नकारः भवति। दकारः नास्ति इति कारणात् तत्र आ रेपः रेपः इति आ तिष्ठति किल? अस्तु अस्तु। दकार पूर्वस्य दकारस्य एव नकारादेशः उक्तः, रेफस्य तु न उक्तः। रेफस्तु तथैव तिष्ठति। सम्यक्। आं महोदय, अवगतम्। आम्। ततः कश्चन सिद्धान्तः उच्यते कार्तिः इति अस्ति। किमुच्यते, बहिरङ्गत्वेन वृद्धेः असिद्धत्वात् नेह इति। पश्यन्तु, कश्चन अस्ति, तस्य नाम अस्ति कृतः। कृधातोः निष्ठाप्रत्ययः कृतः कृत। कृतस्य अपत्यं कार्तिः इति। तर्हि तत्र ह कृत इति शब्दात् अत इञ इत्यनेन तद्धितसूत्रेण अपत्यार्थे इञ इति प्रत्ययः भवति। यथा दक्षस्य अपत्यं दाक्षिः, अपि च दशरथस्य अपत्यं दाशरथिः, एवमेव कृतस्य अपत्यं कार्तिः। तर्हि कृत इञ इञः इ अवशिष्यते। तद्धितेषु च अमादेः इत्यनेन आदिवृद्धिः भवति। ऋकारस्य आर् इति रपरसति अथवा रपरसन् आ इति वृद्धिवर्णः विधीयते। अतः कार्त इ यस्य इति चैत्यनेन तकारोत्तरवर्तिनः इकारस्य लोपः भवति। कार् तकारोत्तरवर्तिनः अकारस्य लोपः भवति। कार्त इ कार्तिः इति रूपं सिद्धं भवति। रूपसिद्धिः अवगता खलु तद्धितान्तस्य?
आं महोदय, हा, अस्तु। अतः इन् इत्यनेन हा, अपत्यार्थे किं ञप्रत्ययः भवति। तस्मात् हा, तद्धितेषु तद्धितेष्वचामादेः इत्यनेन आदिवृत्तिः भवति। हा, आ, तत् कार्त् इति भवति, कार्त् इति भवति, तस्मात् अकारस्य लोपः भवति। तद्धितप्रत्ययेषु अन्ते अकारस्य लोपः भवति यस्येति च इत्यनेन कार्त् यो कार्ति इति भवति। समीचीनं किल? आम्, आम्। इदानीम् अत्र विषयः एषः। कार्ति इत्यत्र रेफात् परः यः तकारः सः निष्ठातकारः अस्ति। यतोहि कार्तिः इत्यत्र यः मूलशब्दः अस्ति तद्धितप्रत्ययस्य प्रकृतिभूतः सः कृत इति अस्ति। सः च कृदन्तः निष्ठान्तः। तत्र क्तप्रत्ययः निष्ठासंज्ञकः। अतः तत्र विद्यमानः यः तकारः सः निष्ठातकारः अस्ति। सः च रेफात् परः अस्ति। अतः रदाभ्यां निष्ठातो नः पूर्वस्य जदः इत्यस्य निमित्तानि अत्र सन्ति। सन्तीति कारणतः तकारस्य नकारः स्यात्। कार्णि ततः णत्वमपि स्यात्। कार्णि ततः तद् विभक्तिकार्ये कृते कारणिः इति अनिष्टं रूपं स्यात् इति अत्र समस्या। समस्या अवगता वा? आं महोदय, तत्र तकारः अस्ति, अपि च तत्र तकारस्य तकारः न तकारस्य कथं भवति? तकारस्य यथा तकारात् निष्ठातकार। पूर्वं रेफः अस्ति। हाँ, हा हाँ। हा। तथाभ्यां सूत्रमस्ति खलु। सूत्रेण तकारस्य नकारादेशः भवति स्यात्, परन्तु अत्र बहिरङ्गत्वेन वृद्धि असिद्धत्वेन न इति उक्तत्वात् नकारादेशः न भवति। परन्तु तकारः तु तप्रत्ययान्त तकारः नास्ति न, धातोः प्रत्ययः अस्ति न। नैव नेतः। निष्ठातकारः एव खलु। आम्, कृ धातुतः, ओ अस्तु अस्तु, कृ धातुतः भवति किल। अस्तु अस्तु, अवगतं महोदय, हम्म, क्षम्यतां। तकारस्य नकारः भवेत्, कार्नि इति भवति। अस्तु अस्तु। हम्म। तर्हि अत्र समाधानमुच्यते। समस्या अवगता चेत् समाधानमुच्यते किं बहिरङ्गत्वेन वृद्धेः असिद्धत्वात् नेह नाम वृद्धिः तद्धितेषु चामादेः सा वृद्धिः बहिरङ्गभूता वर्तते। अल्पापेक्षम् अन्तरङ्गं बह्वपेक्षं बहिरङ्गम् इति अस्ति। सः प्रकृतिः या वर्तते कृता इत्यतः बहिर्भूतस्य इञ प्रत्ययस्य अपेक्षां करोति। इञ अपि इञकारस्य अपेक्षां करोति। अतः बह्वपेक्षत्वात् बहिरङ्गा वर्तते अत्र वृद्धिः। अन्तरङ्गं तु प्रकृते रदाभ्यां निष्ठातो नः पूर्वस्य चदः इति मन्यते। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गम् असिद्धं भवति। तर्हि अन्तरङ्गं कार्यं किं नत्वं। तस्मिन् कर्तव्ये बहिरङ्गं कार्यं यत् अस्ति तद् असिद्धं भवति। बहिरङ्गं किं वृद्धिः येन रेफः लभ्यते। अतः अन्तरङ्गशास्त्रदृष्ट्या दृष्टौ अत्र बहिरङ्गकार्यमेव नास्ति। बहिरङ्गेण कृतं कार्यं वृद्धिः इत्येव नास्ति। अतः अन्तरङ्गं शास्त्रं प्रकृते वृद्धिमेव न पश्यति। वृद्धिमेव न पश्यति, वृद्ध्या लब्धं रेफमपि न पश्यति। अतः निमित्तं न लभ्यते। निमित्तं न लभ्यते इति कारणतः
तत्र तकारस्य नकारः न भवति इति भावः। अस्तु महोदय। एवं खलु तदेव पश्यन्तु अत्र निष्ठातकारस्य रेफात् परस्य नत्वं स्यादिति आह बहिरङ्गत्वेन एतावानेव विचारः स्पष्टम्। तर्हि यत्र यत्र तथितसूत्रं भवति तत्र न भवति वा इति अपि अस्ति वा? तत्र यदि प्रसङ्गः अस्ति रदाभ्याम् इति सूत्रस्य, हा हा, प्रसङ्गः भवेत् अपि च अपि च असिद्धत्वमपि यदि अस्ति, अस्तु। एवमस्ति। तथा अस्ति मान्यः। हा एवं। रेफात् परतः लक्ष्मणन् जी स्पष्टं खलु? आमाचार्य। हा, रेफात् परतः निष्ठातकारस्य अणत्वस्य उदाहरणं तु दृष्टं शीरणः, एवमेव जीरणः इत्यादीनि अन्यानि अपि बहूनि उदाहरणानि भवितुमर्हन्ति। शूर्णः, तूर्णः इत्यादीन्यपि। दकारात् परतः निष्ठातकारस्य किञ्च दकारस्य नत्वस्य उदाहरणद्वयमत्र दत्तमस्ति, छिन्नः भिन्नः इति। तत्र छिदिर्द्वैधीकरण इति धातुः इरित् छिद् अवशिष्यते, क्तप्रत्ययः विधीयते भूते इत्यनेन, निष्ठा इत्यनेन। तथा छिद् त इदानीमत्र दकारात् परतः निष्ठा तकारः अस्ति, अतः तस्य नकारः भवति, पुनः दकारस्यापि नकारः भवति। छिन्न छिन्न छिन्नः विभक्तिकार्ये कृते। एवमेव भिदिर्विदारणे इति धातोः तस्य भिद् अवशिष्यते, क्तप्रत्यये परतः अपि तकारदकारयोः नत्वे सति भिन्नः इति रूपं सिद्धं भवति इति अत्र विशेषः। स्पष्टं वा मन्ये? आं महोदय, स्पष्टमस्ति। सम्यक्। निष्ठातकारस्य नकारादेशसम्बद्धम् इतोपि एकं सूत्रं पठामः। सूत्रं भवति अग्रे संयोगादेरातो धातोर्यण्वतः इति। पदपरिचयम् आदौ प्राप्नुयाम। संयोगादेः षष्ठ्यन्तं भवति। आतः इति तत्र पञ्चम्यन्तं भवति। न संयोगादेः इत्यपि पञ्चम्यन्तम्, आतः इत्यपि पञ्चम्यन्तं, धातोः इत्यपि पञ्चम्यन्तं, यण्वतः इत्यपि पञ्चम्यन्तम्। सर्वाणि अपि पदानि पञ्चम्यन्तानि एव सन्ति। धातोः इति विशेष्यपदमस्ति चेत् अन्यानि सर्वाणि अपि अत्र विशेषणपदानि सन्ति। धातोः कीदृशात् धातोः? संयोगादेः धातोः। पुनः कीदृशात् धातोः? आतः धातोः, नाम आकारान्तात् धातोः। पुनः कीदृशात् धातोः? यण्वतः धातुः। यण् अस्य अस्ति इति यण्वान्, तस्मात् यण्वतः। पञ्चम्यन्तानि इमानि सर्वाणि अपि सन्ति। रदाभ्यां निष्ठातो नः पूर्वस्य च इत्यतः निष्ठातः इत्यनुवर्तते, नः इति चापि अनुवर्तते। सूत्रस्य अर्थं पश्यन्तु। शेषपूर्णेन सूत्रार्थः उक्तः अस्ति, निष्ठा तस्य नः स्यात्, अर्थात् तादृशः धातुः यस्य आरम्भे आदौ संयोगः भवेत्, हलोनन्तरः संयोगः, सः धातुः आकारान्तः भवेत्, तदन्तविधिना आकारान्तः इत्यर्थः लभ्यते। तस्मिन् धातौ कश्चन यणवर्णः अपि भवेत्। यण् च कः भवति इति वयं जानीमः। तादृशात् धातोः निष्ठा तस्या नत्वं भवति इति अर्थः। यण् इति किमस्ति महोदय? यण् धातोर्यण्वतः इत्यनेन यण् इत्यनेन किं नाम विवक्षितं यण् तत्र? यण् अस्मिन् अस्ति इति यण्वान्, तस्मात् इत्युक्ते यण् इत्युक्ते प्रत्याहारः यण् वा? वर्णः, यण् प्रत्याहारस्य कोऽपि वर्णः, ओ, यण् प्रत्याहारस्य, अस्तु कोऽपि अस्तु। वर्णः तस्मिन् धातौ भवेत् इति। इत्युक्ते आदौ संयोगः भवेत्, संयोगादेः धातोः
यण्वतः संयोगस्य प्रथमः वर्णः यण् भवेत् वा यण् न वर्णः तथा नास्ति, तथा नास्ति, कुत्रापि तस्मिन् यण् भवेत्। ओ कुत्रापि भवेत् वा अस्तु अस्तु यथा द्रा धातुः अस्ति, अत्र आदौ दकाररेफयोः संयोगः अस्ति, यण् अपि अस्ति दकारानन्तरं, सः कः? रेफः। एवं खलु? स्पष्टम्? आम् आं महोदय स्पष्टमस्ति द्राणः, द्राणः इत्यत्र द्रा धातुः ततः निष्ठा इत्यनेन तप्रत्ययः भवति, त अवशिष्यते। यानि निमित्तानि सूत्रे उक्तानि तानि सर्वाणि अपि अत्र सन्ति। तद्रा त ततः प्रताभ्यां निष्ठातो नः पूर्वसज्जः इत्यनेन क्षन्तव्यः। तेन अत्र णत्वं न प्राप्तम्। अतः संयोगादेरातो धातुर्यण्वतः इत्यनेन तकारस्य नकारः द्राण विभक्तिकार्ये कृते द्राणः, द्रा कुत्सायां गतौ इति धातुः अत्र भवति। इत्युक्ते हकारं विहाय अन्येषु वर्णेषु भवति वा महोदय यदि आदौ वर्णः हकारं विहाय अन्यः वर्णः भवेत् नास्ति नास्ति, तथा तु अत्र विचारः नास्ति खलु। यण्वतः इति उक्तं किल द्रा इति धातुः यण् दकारः यवरल, यवरल चत्वारः यणवर्णाः। ओ यवर् परन्तु तत्र नास्ति किल द्रा इत्यस्मिन् न न न न, तद् नावगतं मया न जाने किमर्थं न धातुः यणवान भवेत्, उस धातु में हम्म। कहीं भी कोई भी यण प्रत्याहार का वर्ण हो, दैट्स इट। तर्हि दा कथं यण् वर्णः भवेत् द नास्ति खलु, द कः वदति? दकारानन्तरं कः वर्णः अस्ति? आकारः अस्ति ह? रेफः अस्ति वा अस्तु अस्तु क्षम्यताम् रेफः कस्मिन् प्रत्याहारे अन्तर्भवति? यण् प्रत्याहारे। यण् प्रत्याहारे ओ कुत्रापि संयोगः भवेत् अस्तु अपेक्षितः, यण् कुत्रापि भवेत्, यण् आदौ एव भवेत् इति नास्ति, आरम्भे भवेत्, मध्ये भवेत्, अन्ते भवेत्, कुत्रापि भवेत्, यण् अपेक्षितः तावत्। ओ एवं वा अस्तु अस्तु आरम्भे तु महोदय संयोगः अपेक्षितः, सः संयोगः हम्म। कयोश्चिद् वा भवतु, तत्र नास्ति। अस्तु अवगतम् एवम् क्षम्यताम् अस्ति, चिन्ता नास्ति। सम्यक्। द्वितीयम् उदाहरणं स्त्यानः इति अस्ति। अत्र स्त्यै इति धातुः भवति। स्त्यै, स्त्यै धातुः कस्मिन् अर्थे? प्रायः मिश्रणे इति स्मरामि, अथवा अन्यः अर्थः स्यात् वा द्रष्टव्यम् एकक्षणम्। धातुपाठः स्त्यै, आगच्छतु भोः, तावन्तं कालं किमर्थं स्वीकरोषि? तथा स्त्यौ न स्त्यै, यद्दातव्यं स्त्यै। हा, शब्दसङ्घातयोः, सम्यक् सम्यक्। शब्दार्थकः सङ्घातार्थकः नाम समूहार्थकः च भवति। तर्हि प्रकृते किं भवति? स्त्यै इत्यस्मात् धातोः क्तप्रत्ययः निष्ठा इत्यनेन स्त्यै ता, धातोः ऐ इति अस्ति खलु, तस्य आदेश उपदेशेष इत्यनेन आत्वं भवति, आकारादेशः। स्त्या अ, इदानीम् एषः धातुः आकारान्तः अपि अस्ति, संयोगः तु अस्य आरम्भे अस्ति एव सकारतकारयोः, किञ्च यण् अपि अस्मिन् अस्ति यकारः, अतः निष्ठातकारस्य नकारः भवति स्त्यानः इति। सम्यक् स्पष्टम्? आम् आम् ततः ग्लानः इत्यस्ति। अत्र धातुः अस्ति ग्लै, ग्लै हर्षक्षये। अत्रापि तप्रत्ययः भवति, आदे च उपदेशेष इति ग्लै, लै इत्यत्र ऐ इत्यस्य आकारादेशः क्रियते, ग्ला त। इदानीम् एषः धातुः एकदेशविकृतन्यायेन आकारान्तः अपि सम्पन्नः, नाम वस्तुतः धातुः ऐकारान्तः, परन्तु विशेषविधानेन आकारान्तः जातः अस्ति तु धातुरेव। अत्र गकारलकारयोः संयोगः अपि अस्ति आदौ, किञ्च यणवर्णः लकारोऽपि अस्ति, अतः तकारस्य नकारादेशः भवति, ग्लानः इति प्रयोगः सिद्धः भवति मान्यः।
आचार्य कृदन्तपुटम् आनयतु आचार्य, अत्र धातुपाठः अस्ति। कुत्र कुत्र? अत्र सिद्धान्तकौमुदी। धातु, हा, अष्टाध्यायी.com वा? न न, आम् पुस्तकं दर्शयति वा, नो चेत् किम् इच्छति भवान्? आम्, पुस्तकं कृदन्तपाठं दर्शयतु, अत्र धातुपाठमस्ति। फलके भवता किं दृश्यमानमस्ति अधुना? फलं धातुपाठं। धातुपाठः। तर्हि भवान् कौमुद्याम् अष्टाध्यायी.com मध्ये कृदन्तप्रकरणम् इच्छति वा? न न, न न न न, पुस्तक भवान् भवतः पुस्तकं पाठयति खलु, हा, तर्हि एतत् यद् मया अधुना तद् न दर्श्य दृश्यते। अधुना वंशीजी भवत्या नास्ति नास्ति महोदय, धातुपाठमेव पश्यामि। तथा वा? एकक्षणम् एकक्षणं पुनः कट् कृत्वा पुनः शेर् करोतु। पुनः शेर् करोमि। अधुना किं दृश्यते? आगच्छति न, अधुना आगच्छति आम् महोदय। आम् आम्, आचार्य। आम्। आमामाम्। तर्हि स्त्यानः, मया एतद् न ज्ञायते, अद्य मम सङ्गणकदेवता रुष्टा अस्ति इति भाति। स्त्यानः ग्लानः इति रूपद्वयम् अधुना साधितम् अस्माभिः। स्त्यै धातोः क्तप्रत्ययं कृत्वा स्त्यानः, ग्लै धातोः क्तप्रत्ययं कृत्वा ग्लानः इति। प्रक्रिया यथा यथा उक्ता तथा तथा स्पष्टा वा मान्यः? आम्, बहु स्पष्टमस्ति महोदय। लक्ष्मणन् जी? आम् आचार्य। सम्यक्। तर्हि अग्रिमं पठामः अथवा अग्रिमकक्षायां यथा भवताम् इच्छा? अग्रिमकक्षायां पठामि अस्तु महोदय। अस्तु मान्यः। तर्हि सूत्रद्वयं मङ्गलाचरणं, हा, पठामः, यतोहि पुनः मङ्गलाचरणं स्मरणं कुर्मः। सम्यक् भवेत्। सम्यक् सम्यक्। अस्तु मङ्गलम्। ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य पूर्वकृदन्तप्रकरणस्य अस्य एषः 78तमः पाठः अस्माकं क्रमे सम्पन्नः। अग्रिमकक्षायाम् अग्रिमं सूत्रमादाय पुनः उपस्थिताः भविष्यामः। तावता नमस्सर्वेभ्यः भवद्भ्यः मान्याः। नमो नमः। शुभदिनम्।